अथातोऽन्नस्वरूपविज्ञानीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। रक्तो महान् सकलमस्तूर्णकः शकुनाहृतः। सारामुखो दीर्घशूको रोध्रशूकः सुगन्धिकः। पुण्ड्रः पाण्डुः पुण्डरीकः प्रमोदो गौरसारिवौ। काञ्चनो महिषशूको दूषकः कुसुमाण्डकः। लोहवालाख्यः कर्दमाः शीतभीरुकाः। पतङ्गास्तपनीयाश्च ये चान्ये शालयः शुभाः। स्वादुपाकरसस्निग्धा वृष्या बद्धाल्पवर्चसः। कषायानुरसाः पथ्यलघवो मूत्रलहिमाः। शूकजेषु वरस्तत्र रक्तस्तृष्णात्रिदोषः। माहास्तमनुकलमस्तं चाप्यनुततः परे। यवकाहायनाः पांसु बाष्पनैषधकादयः। गुरवस्निग्धाः पाकेम्लाश्लेष्मपित्तलाः। सृष्टमूत्रपुरेशाश्च पूर्वं पूर्वं च निन्दिताः। स्निग्धो हि लघुस्वादुदुस्त्रिदोषघ्नस्थिरो हिमः। षष्टिको व्रीहिषु श्रेष्ठो गौरश्चासितगौरतः। ततः क्रमान्महाव्रीहिकृष्णव्रीहिजतोमुखाः। कुक्कुटाण्डकलावाख्यपारावतकशूकराः। वरकोद्दालकोज्ज्वालचीनशारददर्दुराः। गन्धरुविन्दाश्च गुणैरल्पान्तराः स्मृताः। स्वादुरम्लविपाकोऽन्यो व्रीहिः पित्तकरो गुरुः। बहुमूत्रपुरेशोष्मा त्रिदोषस्त्वेव पाटलः। स्वादुरम्लविपाकोऽन्यो व्रीहिः पित्तकरो गुरुः। बहुमूत्रपुरेशोष्मा त्रिदोषस्त्वेव पाटलः। भग्नसन्धानकृत्रत्प्रियं गुरुब्रह्मणी गुरुः। कोरदोषः परङ्ग्राही स्पर्शे शीतो विषापहः। रूक्षः गुरुस्वादुः सरो विड्वातकृद्यवः। वृष्यस्थैर्यकरो मूत्रमेदः पित्तकफाञ्जयेत्। पीनसश्वासकासोरुस्तम्भकण्ठत्वगामयान्। न्यूनो यवादनुयवारुक्षोष्णो वंशजो यवः। वृष्यशीतो गुरुस्निग्धो जीवनो वातपित्तः। सन्धानकारी मधुरो गोधूमस्थैर्यकृत्सरः। पथ्यानन्दीमुखी शीताकषाय मधुरा लघुः। मुद्गाढकीमसूरादिशिम्बी धान्यं विबन्धकृत्। कषायं स्वादु सङ्ग्राहि कटुपाकं हिमं लघु। मेदश्लेष्मास्त्रपित्तेषु हितं लेपोपसेकयोः। वरोत्रमुद्गोल्पचलः कलायस्त्वतिवातलः। राजमाशो निलकरो रूक्षो बहुशकृद्गुरुः। उष्णलत्थाकेम्लाः शुक्राश्मश्वासपीनसान्। कासार्षकभवातांश्च घ्नन्ति पित्तास्रदाः परम्। निष्पावो वातपित्तास्रस्तन्यमूत्रकरो गुरुः। सरो विदाही दृक्षुक्रकफशोफविषापहः। माषस्निग्धो बलश्लेष्ममलपित्तकरः सरः। गुरूष्णो निलः स्वादुः शुक्रवृद्धिविरेककृत्। फलानि माषवद्विद्यात् काकाण्डोलात्मगुप्तयोः। उष्णस्त्वच्यो हिमस्पर्शे केश्यो बल्यस्तिलो गुरुः। अल्पमूत्रः कटुः पाके मेधाग्निकफफपित्तकृत्। स्निग्धो मा स्वादुतिक्तोष्णा कफपित्तकरी गुरुः। दृक्शुक्रहृत्कटुः पाके तद्वद्बीजं कुसुम्भजम्। माषोऽत्र सर्वेष्ववरो यवकः शूकजेषु च। नवन्धान्यमभिष्यन्दिलगरु संवत्सरोषितम्। शीघ्रजन्म तथा सूप्यन्निस्तुषं युक्तिभर्जितम्। मण्डपे या विलेपीना मोदनस्य च लाघवम्। यथा पूर्वं शिवस्तत्र मण्डो वातानुलोमनः। तृग्लानि दोषशेषघ्नः पाचनो धातुसाम्यकृत्। स्रोतो मार्दवकृत्स्वेदी सन्धुक्षयति चानलम्। क्षतृष्णाग्लानि दौर्बल्यकुक्षिरोगज्वरापः। मलानुलोमनी पथ्यापेया दीपनपाचनी। विलेपी ग्राहिणी हृद्याष्णाघ्नी दीपनीहिता। व्रणाक्षिरोगसंशुद्धदुर्बलस्नेहपायिनाम्। सुधौ प्रसृतस्विन्नोत्यक्तोष्मा चौदनो लघुः। यश्चाग्नेयौषधक्वाथसाधितो भृष्टतण्डुलः। विपरीतो गुरुः क्षीरमांसाद्यैर्यश्च साधितः। इति द्रव्यक्रियायोगमानाद्यैः सर्वमादिशेत्। ब्रह्मणः प्रीणनो वृष्यश्चक्षुष्यो व्रणहां रसः। मौद्गस्तु पथ्यः संशुद्धव्रणकण्ठाक्षिरोगिणाम्। वातानुलोमी कौलत्थो गुल्मतूनी प्रतूनिजित्। तिलपिण्याकविकृतिः शुष्कशाकं विरूढकम्। षण्डाकीवटकन्दृघ्नं दोषलङ्ग्लपनं गुरु। रसाला ब्रह्मणी वृष्या स्निग्धा बल्या रुचिप्रदा। श्रमक्षुतृट्क्लमहरं पानकं प्रीणनं गुरु। विष्टम्भिमूत्रलं हृत्यं यथाद्यगुणं च तत्। लाजास्तृच्छर्द्यती सारमेहमेदः कफच्छिदः। कासपित्तोपशमनादीपना लघवो हिमाः। पृथुका गुरवो बल्याः कफविष्टम्भकारिणः। धानाविष्टम्भिनी रूक्षा तर्पणी लेखनी गुरुः। सक्तवो लघवः क्षुत्रुक्षमनेत्रामयव्रणान्। घन्तिसन्तर्पणाः पानात् सद्य एव बलप्रदाः। नोदकान्तरितान्न द्विर्न निशायान्न केवलान्। त्वा न द्विजैश्छित्त्वा सक्तू नद्यान्न वा बहून्। पिण्याकोग्लपनो रूक्षो विष्टम्भे दृष्टिदूषणः। वेसवारो गुरुस्निग्धो बलोपचयवर्धनः। मुद्गादिजास्तु गुरवो यथा द्रव्यगुणानुगाः। कुकूलकर्परभ्राष्ट्रकन्द्वङ्गारविपाचितान्। एकयोनीं लघून् विद्यादपूपानुत्तरोत्तरम्। हरिणैणकुरङ्गर्क्षगोकर्णमृगमातृकाः। शशशम्बरचारुष्कशरभाद्या मृगाः स्मृताः। लाववार्तीकवर्तीररक्तवर्त्मककुक्कुभाः। कपिञ्जलोपचक्राख्यचकोरकुरुबाहवः। वर्तको वर्तिका चैव तित्तिरिः क्रकरः शिखी। ताम्राचूडाख्यबकरगो नर्दगिरिवर्तिकाः। तथा शारपदेन्द्राभवरटाद्याश्च विष्किराः। जीवञ्जीवकदात्यूहभृङ्गाह्वशुकसारिकाः। लट्वाकोकिलहारीतकपोतचटकादयः। प्रतुदाभेकगोधाहिष्वाविदाद्याबिलेशयाः। गोखराश्वतरोष्ट्राश्वद्वीपिसिंहर्क्षवानराः। मार्जारमूषकव्याघ्रवृकबभृतरक्षवः। लोपाकजम्बुकश्येन चाशवान्तादवायसाः। शशघ्नीभासकुररगृध्रोलूककुलिङ्गकाः। धूमिका मधुहा चेति प्रसहा मृगपक्षिणः। वराहमहिषन्यं कुरुरुरोहितवारणाः। सृमरश्च मरः खड्गो गवयश्च महामृगाः। हंससारसकादम्बवककारण्डवप्लवाः। बलाकोत्क्रोशचक्रामद्गुक्रौञ्चादयोपचराः। मत्स्यारोहितपाठीनकूर्मकुम्भीरकर्कटाः। शुक्तिशङ्खोद्रशम्बूकशफरीवर्मिचन्द्रिकाः। चुलूकीनक्रमकरशिशुमारतिमिङ्गिलाः। राजीचिलिचिमाद्याश्च मांसमित्याहुरष्टधा। मृग्यं वैष्किरिकं किञ्च प्रातुदं च बिलेशयम्। प्रासहं च महामृग्यमप्चरं मात्स्यमष्टधा। योनिष्वजावीव्यामिश्रगोचरत्वादनिश्चिते। आद्यान् जाङ्गलानूपामध्यौ साधारणौ स्मृतौ। तत्र बद्धमलाः शीता लघवो जाङ्गलाहिताः। पित्तोत्तरे वातमध्ये सन्निपाते कफानुगे। दीपनः कटुकः पाके ग्राही रूक्षो हिमः शशः। ईषदुष्णगुरुस्निग्धा ब्रह्मणा वर्तकादयः। तित्तिरिस्तेष्वपि वरो मेधाग्निबलशुक्रकृत्। ग्राही वर्ण्यो निलोद्रिक्तसन्निपातहरः परम्। नातिपथ्यः शिखीपथ्रः श्रोत्रस्वरवयोद्दशाम्। तद्वच्च कुक्कुटो वृष्यो ग्राम्यस्तु श्लेष्मलो गुरुः। मेधानलकरा हृद्याः क्रकराः सोपचक्रकाः। गुरुः सलवणः काणकपोतः सर्वदोषकृत्। श्लेष्मलाः स्निग्धा वातघ्नाः शुक्रलाः परम्। गुरूष्णस्निग्धमधुरा वर्गाश्चातो यथोत्तरम्। मूत्रशुक्रकृतो बल्या वातघ्नाः कफपित्तलाः। शीता महामृगास्तेषु क्रव्यादप्रसहाः पुनः। लवणानुरसाः पाके कटुका मांसवर्धनाः। जीर्णार्शोग्रहणीदोषशार्तानां परं हिताः। नातिशीतगुरुस्निग्धं मांसमाजमदोषलम्। शरीरधातुसामान्यादनभिष्यन्ति ब्रह्मण् विपरीतमतो ज्ञेयमाविकं ब्रह्मणं तु तत्। शुष्ककासश्रमात्यग्निविषमज्वरपीनसान् कार्श्यं केवलवातांश्च गोमांसं सन्नियच्छति। उष्णो गरीयान् महिषः स्वप्नदार्ढ्यबृहत्वकृत् तद्वद्वराहः श्रमः रुचिशुक्रबलप्रदः। मत्स्याः परं कफकराश्चिलिचीमस्त्रिदोषकृत् लावरोहितगोधैणा स्वे वर्गे वराः परम्। मांसं सद्योहतं शुद्धं वयस्थं च भजेत्यजेत् मृतं भृशं मेद्यं व्याधिवारिविषैर्हतम्। पुंस्त्रियोः पूर्वपश्चार्धे गुरुणी गर्भिणी गुरुः लघुर्योषिच्चतुष्पात्सु विहङ्गेषु पुनः पुमान्। शिरस्कन्धोरुपृष्ठस्य कट्याः सक्थोश्च गौरवम् तथामपक्वाशययोर्यथा पूर्वं विनिर्दिशेत्। शोणितप्रभृतीनां च धातूनामुत्तरोत्तरम् मांसाद्गरीयो वृषणमेढ्रवृक्कयकृद्गुदम्। शाकं पाठाषठी सूषा सुनिषण्णसतीनजम् त्रिदोषघ्नं लघुग्राहिसराजक्षववास्तुकम्। सुनिषण्णोऽग्निकृद्दृश्यस्तेषु राजक्षवः परम् ग्रहण्यरशो विकारघ्नो वर्चो भेदितु वास्तुकम्। हन्ति दोषत्रयं कुष्ठं वृष्यासोष्णारसायनी काकमाची सरास्वर्या चाङ्गेर्यं लाग्निदीपनी। ग्रहण्यरशो निलश्लेष्महितोष्णा ग्राहिणी लघुः पटोलसप्तलारिष्टशार्ङ्गेष्टावल्गुजामृताः। वेत्राग्रबृहती वासा कुतिलीतिलपर्णिकाः मण्डूकपर्णीकर्कोटकारवेल्लकपर्पटाः। नाडीकलायगोजिह्वावार्ताकं वनतिक्तकम् करीरं कुलकं नन्दीकुचैलाशकुलादनी। कटिल्लङ्केम्बुकं शीतं सकोशातकर्कशम् तिक्तं पाके कटुग्राहिवातलं कफपित्तजित्। हृद्यं पटोलं कृमिनुत्स्वादुपाकं रुचिप्रदम् पित्तलं दीपनं भेदिवातघ्नं बृहतीद्वयम्। वृषन्तु वमिकासघ्नं रक्तपित्तहरं परम् कारवेल्लं सकटुकं दीपनं कफजित्परम्। वार्ताकं कटुतिक्तोष्णं मधुरं कफवातजित् सक्षारमग्निजननं हृद्यं रुच्यमपित्तलम्। करीरमाध्मानकरं कषायं स्वादुतिक्तकम् कोशातकावल्गुजकौ भेदिनावग्निदीपनौ। तण्डुलीयो हिमो रूक्षस्वादुपाकरसो लघुः मदपित्तविषास्रघ्नो मुञ्जातं वातपित्तजित्। स्निग्धं शीतं गुरुस्वादु ब्रह्मणं शुक्रकृत्परम् गुर्वीसरातु पालङ्क्या मदघ्नी चाप्युपोदका पालङ्क्यावत्स्मृतश्चुः स तु सङ्ग्रहणात्मकः। विदारी वातपित्तघ्नी मूत्रला स्वादुशीतला जीवनी ब्रह्मणि कण्ठ्या गुर्वी वृष्या रसायनम्। चक्षुष्या सर्वदोषघ्नी जीवन्ती मधुरा हिमा कूष्माण्डतुम्बकालिङ्गकर्कर्वेर्वारुतिण्डिशम्। तथात्र पुसचीनाकचिर्भटं कफवातकृत् भेदिविष्टम्भ्यभिष्यन्ति स्वादुपाकरसं गुरु। वल्लीफलानां प्रवरं कूष्माण्डं वातपित्तजित् बस्तिशुद्धिकरं वृष्यन्त्रपुसन्त्वतिमूत्रलम्। तुम्बं रूक्षतरं ग्राहिकालिङ्गैर्वारुचिर्भटम् बालं पित्तहरं शीतं विद्यात्पक्वमतोऽन्यथा। शीर्णवृन्तं तु सक्षारं पित्तलं कफवातजित् रोचनं दीपनं हृद्यमष्ठीलानाहनुल्लघु मृणालबिसशालूककुमुदोत्पलकन्दकम्। नन्दीमाशककेलूटशृङ्गाटककसेरुकम् क्रौञ्चादनं कलूड्यं च रूक्षं ग्राहि हिमं गुरु। कलम्बनालिकामार्षकुटिञ्जरकुतुम्बकम् चिल्लीलट्वाकलोणीकाकुरूटकगवेधुकम्। जीवन्तसुंज्वेडगजयवशाकसुवर्चलाः आलुकानि च सर्वाणि तथा सूप्यानि लक्ष्मणम्। स्वादुरूक्षं सलवणं वातश्लेष्मकरं गुरु। शीतलं सृष्टविण्मूत्रं प्रायो विष्टभ्यजीर्यति। स्विन्नन्निष्पीडितरसं स्नेहाढ्यन्नातिदोषलम्। लघुपत्रा तु या चिल्ली सा वास्तुकसमामता। तर्कारी वरुणं स्वादु सतिक्तं कफवातजित्। वर्षाब्भौ कालशाकञ्च सक्षारं कटुतिक्तकम्। दीपनं भेदनं हन्ति गरशोफकफानिलान्। दीपनाः कफवातघ्नाश्चिरबिल्वाङ्कुराः सराः। शतावर्यङ्कुरास्तिक्ता वृष्या दोषत्रयापहाः। रूक्षो वंशकरीरस्तु विदाही वातपित्तलः। पत्तूरो दीपनस्तिक्तः प्लीहार्षः कफवातजित्। कृमिकासकफोत्क्लेदान् कासमर्दो जयेत्सरः। रूक्षोष्णमम्लं कौसुम्भं गुरुपित्तकरं सरम्। गुरूष्णं सार्षपं बद्धविण्मूत्रं सर्वदोषकृत्। यद्बालमव्यक्तरसं किञ्चित् क्षारं सतिक्तकम्। तन्मूलकं दोषहरं लघुसोष्णं नियच्छति। गुल्मकासक्षयश्वासव्रणनेत्रगलामयान्। स्वराग्निसादोदावर्तपीनसांश्च महत्पुनः। रसे पाके च कटुकमुष्णवीर्यं त्रिदोषकृत्। गुर्वभिष्यन्ति च स्निग्धसिद्धं तदपि वातजित्। वातश्लेष्महरं शुष्कं सर्वं मामन्तु दोषलम्। कटूष्णो वातकफः पिण्डालुः पित्तवर्धनः। कुठेरशिग्रुसुरससुमुखासुरिभूस्तृणम्। फणिज्जार्जकजम्बीरप्रभृतिग्राहिशालनम्। विदाहि कटुरूक्षोष्णं हृद्यं दीपनरोचनम्। दृक्शुक्रकृमिहृत्तीक्ष्णं दोषोत्क्लेशकरं लघु। हिध्माकासविषश्वासपार्श्वरुक्पूतिगन्धः। सुरसः सुमुखो नातिविदाही गरशोफः। आर्द्रिकातिक्तमधुरा मूत्रला न च पित्तकृत्। लशुनो भृशतीक्ष्णोष्णः कटुपाकरसः सरः। हृद्यः केश्यो गुरुर्वृष्यस्निग्धो रोचनदीपनः। भग्नसन्धानकृद्बल्यो रक्तपित्तप्रदूषणः। किलासकुष्ठगुल्मार्षो मेहक्रिमिकफानिलान्। सहिध्मापीनसश्वासकासान् हन्ति रसायनम्। पलाण्डुस्तद्गुणन्यूनः श्लेष्मलो नातिपित्तलः। कफवातार्षसां पथ्यस्वेदेभ्यवृतौ तथा। तीक्ष्णो ग्रञ्जनको ग्राही पित्तिनां हितकृन्नसः। दीपनः सूरणो रुच्यः कफघ्नो विशदो लघुः। विशेषादर्शसां पथ्यो भूकन्दस्त्वतिदोषलः। पत्रे पुष्पे फलेनाले कन्दे च गुरुताक्रमात्। वराशाकेषु जीवन्ती सार्षपन्त्ववरं परम्। द्राक्षाफलोत्तमवुष्या चक्षुष्या सृष्टमूत्रविट्। स्वादुपाकरसा स्निग्धा सकषाया हिमा गुरुः। निहन्त्यनिलपित्तास्रतिक्तास्य त्वमदात्ययान्। तृष्णाकासश्रमश्वासस्वरभेदक्षतक्षयान्। उद्रिक्तपित्ताञ्जयति त्रीन् दोषान् स्वादुदाडिमम्। पित्ताविरोधिनात्युष्णमम्लं वातकफापहम्। सर्वं हृद्यं लघुस्निग्धं ग्राहिरोचनदीपनम्। मोचखर्जूरपनसनारिकेलपरूषकम्। आम्राततालकाश्मर्यराजादनमधूकजम्। सैवीरबदराङ्कोल्लफल्गुश्लेष्मातकोद्भवम्। वातामाभिषुकाक्षोडमुकूलकनिकोचकम्। उरुमाणं प्रियालं च ब्रह्मणं गुरुशीतलम्। दाहक्षतक्षयहरं रक्तपित्तप्रसादनम्। स्वादुपाकरसं स्निग्धं विष्टम्भिकफशुक्रकृत्। फलं तु पित्तलं तालं सरं काश्मर्यजं हिमम्। शकृन्मूत्रविबन्धघ्नं केश्यं मेध्यं रसायनम्। वातामाद्युष्णवीर्यं तु कफपित्तकरं सरम्। परं वातहरं स्निग्धमनुष्णं तु प्रियालजम्। प्रियालमज्जा मधुरो वृष्यः पित्तानिलापहः। कोलमज्जा गुणैस्तद्वच्छर्दिः कासजिच्च सः। पक्वं सुदुर्जरं बिल्वं दोषलं पूतिमारुतम्। दीपनं कफवातघ्नं बालं ग्राह्युभयं च तत्। कपित्थमामं कण्ठघ्नं दोषलं दोषघातितु। पक्वं हिध्मावमथुजित् सर्वं ग्राहि विषापहम्। जाम्बवं गुरुविष्टम्भिशीतलं भृशवातलम्। सङ्ग्राहिमूत्रशकृतोरकण्ठ्यं कफपित्तजित्। वातपित्तास्रकृद्बालं बद्धास्थि कफपित्तकृत्। गुरुवां वातजित्पक्वं स्वाद्वम्लं कफशुक्रकृत्। वृक्षाम्लं ग्राहिरूक्षोष्णं वातश्लेष्महरं लघु। शम्या गुरूष्णं केशघनं रूक्षं पीलुतु पित्तलम्। कफवातहरं भेदि प्लीहार्षः कृमिगुल्मनुत्। सतिक्वादु यत्पीलुवात्युष्णं तत्त्रिदोषजित्। त्वक्तिक्तकटुका स्निग्धा मातुलुङ्गस्य वातजित्। बृंहणं मधुरं मांसं वातपित्तहरं गुरु। लघुतत्केसरं कासश्वासहिध्मामदात्ययान्। आस्यशोषानिलश्लेष्मविबन्धच्छर्द्यरोचकान्। गुल्मोदरार्शशूलानि मन्दाग्नित्वं च नाशयेत्। भल्लातकस्य त्वं मांसं बृंहणं स्वादुशीतलम्। तदस्थ्यग्निसमं मेध्यं कफवातहरं परम्। स्वाद्वम्लं शीतमुष्णं च द्विधा पालेवतं गुरु। रुच्यमत्यग्निशमनं रुच्यं मधुरमारुकम्। पक्वमाशुजरां याति नात्युष्णगुरुदोषलम्। द्राक्षापरूषकं चार्द्रमम्लं पित्तकफप्रदम्। गुरूष्णवीर्यं वातघ्नं सरं सकरमर्दकम्। तथाम्लं कोलकर्कन्धुलकुचाम्रातकारुकम्। ऐरावतं दन्तशठं सतूदं मृगलिण्डिकम्। नातिपित्तकरं पक्वं शुष्कं च करमर्दकम्। दीपनं भेदनं शुष्कमम्लीकाकोलयोः फलम्। तृष्णाश्रमक्लमच्छेदि लघ्विष्टं कफवातयोः। फलानामवरं तत्र लकुचं सर्वदोषकृत्। हिमानलोष्णदुर्वातव्याललालादिदूषितम्। जन्तुजुष्टं जले मग्नमभूमिजमनार्तवम्। अन्यधान्ययुतं हीनवीर्यं जीर्णतयाति च। धान्यं त्यजेत्तथा शाकं रूक्षसिद्धमकोमलम्। असञ्जातरसं तद्वच्छुष्कं चान्यत्र मूलकात्। प्रायेण फलमप्येवं तथामं बिल्ववर्जितम्। विष्यन्दिलवणं सर्वं सूक्ष्मं सृष्टमलं मृदु। वातघ्नं पाकितीक्ष्णोष्णं रोचनं कफपित्तकृत्। सैन्धवं तत्र सस्वादुवृष्यं हृद्यं त्रिदोषनुत्। लघ्वनुष्णं दृशः पथ्यमविदाह्यग्निदीपनम्। लघुसौवर्चलं हृद्यं सुगन्ध्युद्गारशोधनम्। कटुपाकं विबन्धघ्नं दीपनीयं रुचिप्रदम्। ऊर्ध्वाधः कफवातानुलोमनं दीपनं बिडम्। विबन्धानाहविष्टम्भशूलगौरवनाशनम्। विपाके स्वादुसामुद्रं गुरुश्लेष्मविवर्धनम्। सतिक्तकटुकक्षारं तीक्ष्णमुत्क्लेदि चौद्भिदम्। कृष्णे सौवर्चलगुणालवणे गन्धवर्जिताः। लोमकं लघुपांसूत्थं सक्षारं श्लेष्मलं गुरु। लवणानां प्रयोगे तु सैन्धवादिप्रयोजयेत्। गुल्महृद्ग्रहणी पाण्डुप्लीहानाहगलामयान्। श्वासार्षः कफकासांश्च शमयेद्यवशूकजः। क्षारः सर्वश्च परमं तीक्ष्णोष्णः कृमिजिल्लघुः। पित्तासृग्दूषणः पाकी छेद्यहृद्यो विदारणः। अपथ्यः कटुलावण्याच्छुक्रौजः केशचक्षुषाम्। हिङ्गुवातकफानाह शूलघ्नं पित्तकोपनम्। कटुपाकरसं रुच्यं दीपनं पाचनं लघु। कषाया मधुरा पाके रूक्षा विलवणा लघु। दीपनी पाचनी मेध्या वयसस्थापनी परम्। उष्णवीर्यासरायुष्या बुद्धीन्द्रियबलप्रदा। कुष्ठवैवर्ण्यवैश्वर्यपुराणविषमज्वरान्। शिरोक्षिपाण्डुद्रोगकामलाग्रहणी गदान्। सशोषशोफाती सारमेदमोहवमिक्रिमीन्। श्वासकासप्रसेकार्षः प्लीहानाहगरोदरम्। विबन्धं स्रोतसाङ्गुल्ममूरुस्तम्भमरोचकम्। हरीतकी जयेद्व्याधींस्तांश्च कफवातजान्। तद्वदामलकं शीतमम्लं पित्तकफापहम्। कटुपाके हिमं केश्यमक्षमीषच्च तद्गुणम्। इयं रसायनवरात्रिफलाक्ष्यामयापहा। रोपणी त्वग्दक्लेदमेदो मेहकफास्त्रजित्। सकेसरं चतुर्जातं त्वक्पत्रैलं त्रिजातकम्। पित्तप्रकोपि तीक्ष्णोष्णं रूक्षं रोचनदीपनम्। रसे पाके च कटुकं कफघ्नं मरिचं लघु। स्वादुषीतार्द्रा गुरुवी स्निग्धा च पिप्पली। सा शुष्का विपरीता तस्निग्धा वृष्या रसे कटुः। स्वादुपाकानिलश्लेष्मश्वासका सापहासरा। न तामत्युपयुञ्जीतरसायनविधिं विना। नागरन्दीपनं वृष्यं ग्राहि हृद्यं विबन्धनुत्। रुच्यं लघुस्वादुपाकं स्निग्धोष्णं कफवातजित्। तद्वदार्द्रकमेतच्च त्रयन्त्रिकटुकं जयेत्। स्थौल्याग्निसदनश्वासकासश्लीपदपीनसान्। चविकापिप्पलीमूलं मरिचाल्पान्तरं गुणैः। चित्रकोऽग्निसमः पाकेशोफार्षः कृमिकुष्ठः। पञ्चकोलकमेतच्च मरिचेन विना स्मृतम्। गुल्मप्लीहोदरानाहशूलघ्नं दीपनं परम्। बिल्वकाश्मर्यतर्कारी पाटलाटिण्टुकैर्महत्। जयेत्कषायतिक्तोष्णं पञ्चमूलं कफनिलौ। ह्रस्वं बृहत्यं शुमतिद्वयगोक्षुरकैः स्मृतम्। स्वादुपाकरसन्नातिशीतोष्णं सर्वदोषजित्। बला पुनर्नवैरण्डशूर्पपर्णीद्वयेन तु। मध्यमं कफवातघ्नं वातिपित्तकरं सरम्। अभीरुवीराजीवन्ती जीवकर्षभकैः स्मृतम्। जीवनाख्यं तु चक्षुष्यं वृष्यं पित्तानिलापहम्। तृणाख्यं पित्तजिद्दर्भकासेक्षुशरशालिभिः। शूकशिम्बीजपक्वान्नमांसशाकफलौषधैः। वर्गितैरन्नलेशो यमुक्तो नित्योपयोगिकः। इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचि तायमष्टाङ्गहृदयसंहितायां सूत्रस्थानेऽन्नस्वरूपविज्ञानीयो नाम षष्ठोऽध्यायः।